सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु यत्र यत्र गच्छसि पश्य तत्र संस्कृतं यत्र यत्र गच्छसि पश्य तत्र संस्कृतं संस्कृतेः संरक्षणं कुरु संस्कृतेन सम्भाषणं कुरु जीवनस्य परिवर्तनं कुरु जीवनस्य लक्ष्यमस्ति किम् जीवनस्य लक्ष्यमेव संस्कृतस्य वर्धनम् स्फूर्तिरस्ति तत्र प्रीतिरस्ति स्फूर्तिरस्ति प्रीतिरस्ति संस्कृतस्य वर्धने जिजीविषाम संस्कृताय रक्षयाम संस्कृतिं जिजीविषाम संस्कृताय रक्षयाम संस्कृतिं समर्पयाम संस्कृताय जीवनम् समर्पयाम संस्कृताय जीवनम् संस्कृतेन सम्भाषणं कुरु सर्वेभ्यो नमः। सिंहपुरी संस्कृत भारत्याः 2022 संस्कृत उत्सवे 6th दिनस्य कार्यक्रमे सर्वेषां हार्दिक स्वागतम्। अद्यतन कार्यक्रमस्य शुभारम्भं ध्येयमन्त्रेण कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानं हात्हुतं मन्ये वन्दे संस्कृतमातरम्। मम नाम रश्मिका। अहं सिंहपुर संस्कृत भारत्याः छात्रा। इदानीं प्रार्थना। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्री गुरवे नमः। इदानीं गीतं प्रदर्शयितुम् आगच्छन्ति बालकेन्द्र छात्राः। नमो नमः। मम नाम सुमीरुः। अद्य अहम् एकं गीतं गायामि। क्षीरपानये
नीलवाससे शेषमूर्तये शेषवाहिने हस्तिना नदी कर्षिणी कुडा रामरूपिणी ते नमो नमः धन्यवादः। नमो नमः सर्वेभ्यो। मम नाम वेदान्तगर्ग। अहम् एकम् अवतारगीतं वदामि। देवकी भुवे नन्दनन्दिने गोविहारिणे गोपबन्धवे वेणुगायिने वेत्रपाणये कृष्णरूपिणे ते नमो नमः। धन्यवादः। अद्यतन सुभाषितं पश्यामः वा? नमो नमः। मम नाम श्रीदया। मम नाम श्रीदेव। वयम् एकं सुभाषितानि गायामः। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्यायशोबलम्। अतः a person who always serves the elderly will have an increase on the following things: lifespan, knowledge, success, and strength. Dhanyavadah. इदानीं दिनमेकशब्दं प्रदर्शयितुम् आगच्छन्ति प्रवेशः छात्राः। नमस्सर्वेभ्यः। मम नाम अपराजित। मम नाम अभिजीत। आवां प्रवेश छात्रौ। दिनम् एकपदं कार्यक्रमे सर्वेषां स्वागतम्। संस्कृतभाषायां वस्तोः अनेकानि पर्यायपदानि भवन्ति। वस्तोः केचन लक्षणान् अधिकृत्य पदानि व्युत्पद्यन्ते। अद्य पक्षिः पदस्य केचन पर्यायपदानि तेषाम् अर्थं च दर्शयावः। खगः। कः इत्युक्ते आकाशः। के गच्छति इति खगः। के आकाशे इति गच्छति। One that goes or moves in the sky. अन्यपदमस्ति अण्डजः। अण्डात् जायते इति अण्डजः। Andat, from an egg. Jayate is born. Andajaha, born out of an egg. Anyapadamasti dvijaha. Dvivaram jayate iti dvijaha. Dvivaram, twice. Jayate, born. Dvijaha, born twice. Anyapadamasti needotbhavaha. Needam ityukte nest. Neede, in the nest. Udbhavaha, born. Neede udbhavaha iti needotbhavaha, born in a nest. Anyapadam nagaukaha. Nage ityukte vrikshaha.
वा पर्वतः, tree or mountain. ओकः इत्युक्ते गृहं वा वसस्थलम् or home. नगे ओकः, नगौकः, dwells in the tree or mountain. एतानि पक्षिः पदस्य पर्यायपदानि. धन्यवादः. इदानीं सप्तऋषीणाम् उपरि सम्भाषणम्. अद्यः कश्यप ऋषिः. नमो नमः सर्वेभ्यः. अद्य अहं सप्तऋषि कश्यपस्य विषये किञ्चित् वक्तुम् इच्छामि. सप्तऋषयः चतुर्युगेषु लोकं विनयं जागरन्ति. ते देवेन सह भूलोके शान्तिं पालयितुं कार्यं कुर्वन्ति. सप्तऋषयः एकस्मै मन्वन्तराय वसन्ति. एकमन्वन्तरे 30 कोटि 67 लक्षं 20,000 मनुष्यवर्षाणि सन्ति. प्रलयकाले सप्तऋषयः देवेन संविशन्ति. तत्पश्चात् नूतन सप्तऋषीणां प्रस्थापनम् आगामि मन्वन्तराय भविष्यन्ति. यदा सप्तऋषयः पूर्णतः देवम् अचेतन् तैः ब्रह्मऋषयः अपि ख्यायताः. वर्तमानं मन्वन्तरं वैवस्वतमन्वन्तरः अस्ति. बृहदारण्यक उपनिषदः अनुसारेण एतस्य मन्वन्तरस्य सप्तऋषीणां कश्यप महर्षिः अपि एकः. एतस्य मन्वन्तरस्य सप्तऋषीणाम् अन्यमहर्षयः अत्रि, भृगु, कुत्स, वसिष्ठ, गौतम, आङ्गिरसः सन्ति. कश्यपः पश्य को भवति. एतत् श्लोकं सर्वान् परिचयं भवन्ति. एतत् श्लोकम् अरुणप्रश्ने सूर्यनमस्कारमन्त्रे 33 छन्दे आसीत्. कश्यप महर्षि एकः महापण्डितः अभवत्. तस्मात् तपशक्तेः सह भविष्यविषयाणि द्रष्टुं क्षमतां प्राप्तवान् आसीत्. अतः श्लोकस्य प्रकारेण कश्यपः नाम अपि प्राप्तवान् इति सर्वेभ्यः विचारः. कश्यप ऋषिः ऋग्वेदस्य 9म मण्डले अनेकानि सूक्तानि रचयितः. सः तस्य शिष्यैः सह सोमपवमान सूक्तानि अपि रचयितः. कश्यप महर्षेः पितुः मरीचि महोदयः ब्रह्मदेवस्य मानसिकपुत्रः आसीत्. कश्यप महर्षेः मातुः नाम कला महोदया आसीत्. सः अस्कीनिदक्ष प्रजापतयोः 13 पुत्रीं विवाहितवान्. तदनन्तरम् अदिति कश्यप महर्षयोः एकः पुत्रः जातः. तत्पुत्रः वामनावतारेण स्वयं भगवान् हरिः आसीत्. कश्यप महर्षेः च खद्रोः अपि एकः पुत्रः जातः. सः गरुडदेवः एव.
कश्यपमहर्ष्योः अन्यः पुत्राः सूर्यदेवः, देवेन्द्रः, वायुदेवः अन्तर्भवन्ति। क्रिस्टोफर् स्नेटन् अनुसारेण हिमगिरिजाले अतीते कश्यपमिरा नाम्ना एकः सरोवरम् आसीत्। कश्यपमहर्षिः तत् सरोवरस्य तोयान् विरेचयित्वा तस्य पाठशालां स्थापनं कृतवान् आसीत्। तत् क्षेत्रं कशमीरनाम्ना अद्यः आसीत्। कशमीर नाम कश्यपमिरा शब्दस्य हृत्स्वाकारं भवेत् इति ऐतिहासिकान् विचारः। हिन्दुसाहित्य अनुसारेण कश्यपमहर्षिः एव भगवान् कृष्णस्य पित्रा वसुदेवेन अवतरितः। एकदा कश्यपमहर्षिः तस्य आश्रमे एकः मधुपर्कयज्ञं देवेभ्यः चोदितवान्। यज्ञाय बहुमधुपर्कान् अयाचत। अतः सः वरुणदेवं घोरतपसं कृतवान्। वरुणदेवः प्रसन्नं भूत्वा कश्यपमहर्षि पुरतः भातवान्। वरुणदेवं तस्य समस्यां वदितवान्। वरुणदेवः तत् पावनधेनुं यज्ञपर्यन्तं प्रतिदधातुम् अपि आदिशतवान्। सुयज्ञः बहुदिनेभ्यः अभवत्। पावनधेनुः असीमितमधुपर्कान् अजागरिता। धेनोः अद्भुतशक्तिं दृष्ट्वा कश्यपमहर्षिः किञ्चित् गर्दयितवान्। सः धेनुं विषयीकर्तुं निर्णयितवान्। अल्पसमयानन्तरं वरुणदेवः कश्यपमहर्षिं धेनुं प्रतिददातुं स्मारयितवान्। कश्यपमहर्षिः उक्तवान्, धेनुं ब्राह्मणं दत्तः। ब्राह्मणात् प्रतिलातुं पापं भवन्ति। अतः वरुणदेवेन धेनुं प्रतिददातुं निर्बन्धं न करणीयः। वरुणदेवः तस्य उत्तरं श्रुत्वा असन्तुष्टः अभवत्। अतः वरुणदेवः ब्रह्मदेवं कथयितवान्। ब्रह्मदेवः कश्यपमहर्षिं लोभं त्यजतुं सावधानीं कृतवान्। परन्तु कश्यपमहर्षिं न विभावयितवान्। ब्रह्मदेवः तत्क्षणं कश्यपमहर्षिं भूलोके जन्माय अशपथ। तदनन्तरं कश्यपमहर्षि तस्य दोषम् अनुभूत्य क्षमां याचयितवान्। ब्रह्मदेवः अपि तस्य सम्भ्रमकार्यम् अनुभवितवान्। ब्रह्मदेवः तस्य शापं परिशोधित्य पुनः उक्तवान्, तव शापम् अभयितुम् अशक्यम्। अतः त्वं यादवकुले गोपालकेन जातः, किन्तु भगवान् हरिः स्वयं भवतः पुत्रः जातः। तत्पश्चात् कश्यपमहर्षिः वसुदेवेन च भगवान् कृष्णः तस्य पुत्रः त्रेतायुगे जातः। तत्पश्चात् कश्यपमहर्षि नाम्ना कश्यपगोत्रः अपि समर्थयितवान्। अद्यः अपि अनेकजनाः एतद् गोत्रं रचन्ते। उत्तरत्रः इदानीं गोत्राय उपगणान् निर्मातः। एवमेव कश्यपमहर्षेः अनेकाः ख्यातीनः सन्ति। समयकारणात् स्वल्पमेव अत्र व्याख्यायितुं सम्भवे। कश्यपमहर्षिं प्रति सर्वेभ्यः सुप्रतिभाम् अलभत इति अहं मन्ये। सिङ्गपूर संस्कृत भारतीं
एतस्मै अवकाशाय मम धन्यवादः। जयतु संस्कृतम्। सरि ग म प द नि सा। सप्तस्वराणाम् उपरि सम्भाषणं कर्तुम् आगच्छति श्रीमती वैष्णवी आनंद। नमो नमः। ह्यः वयं पञ्चमस्वरस्य विवरणम् अजानीमः। तत्सम्बन्धे अथ अतीव महत्त्वपूर्णसूचना जानामः। 270 रागैः मेलकर्ता वर्गीकरणं जानीमः। एवमेव 800 रागाणाम् अन्यमेलकर्ता वर्गीकरणम् अस्ति। एतेषु मेलकर्तारागेषु अधिकं 36 रागाः पञ्चमवर्जितरागाः सन्ति। पञ्चमस्य स्थानं प्रतिमध्यमं स्वरस्य प्रयोगम् अस्ति। इदानीं दैवतस्वरः। सप्तस्वरस्य षष्ठकस्वरः दैवतस्वरः अस्ति। अस्य स्वरस्य 3 प्रकारः अर्थात् 3 स्वरस्थानानि सन्ति। शुद्धदैवत द, चतुश्रुतिदैवत द च षट्श्रुतिदैवत द भवन्ति एकाः निश्चितश्रुत्याम्। दैवतस्वरस्य स्थानं दन्ते। संस्कृतभाषायामपि ध व्यञ्जनस्य स्थानं दन्तस्थानम् अस्ति। दैवतस्वरस्य देवताया नैवेद्यं शुद्धान्नं च पूजनार्थं करवीरपुष्पम् अस्ति। दैवतस्वरस्य देवतायाः वाहनं शुकवाहनम्। दक्षिणभारतीयसङ्गीतसम्प्रदाये दैवतस्वरस्य नाम विळरि इति। अस्य स्वरस्य शब्दम् अश्वस्य शब्दम् इव श्रूयते। इदानीं दैवतस्वरस्य ध्यानश्लोकं शृण्वामः। यस्यावपूर्णव सुधारस निर्विशेषं पीतां तदप्यतितरां नयनैर्महेशः आपीयमानाम् अहितोऽपि ददातिरेव तां देवतम् अनुगृणम् अनिशं नमामि। अथ पर्यन्तं वयं सर्वे प्रतिदिनं ध्यानश्लोकं शृणुमः। गीतं वा गानं रूप अस्ति श्लोकानां। तत् गानरूपं किं? तत् रागस्य स्वराणां मूर्छनाः अस्ति। गमकेन सहायमेन स्वरः सौन्दर्यं प्राप्नोति। येन सहेन रागस्य आलापना भवति। अस्तु अलम्। अन्तिमस्वरस्य विवरणार्थं पुनर्मिलामः। नमो नमः। इदानीं महत्त्वपूर्णक्षेत्राणां विषये विशेषसम्भाषणम्। सर्वेभ्यः नमो नमः। अद्य अहं हम्पीनगरविषये किञ्चित् वक्तुम् इच्छामि। अधिकरणं च अभिगम्यताम्। लोकेशन् and accessibility. हम्पी शब्दं हम्पीनगरे स्थितं पर्वतसमूहम् अधिकरोति। हम्पी तुङ्गभद्रा नदीतटे मध्यकर्णाटकराज्यस्य पूर्वदिग्भागे आन्ध्रप्रदेशस्य सीमां समीपे अस्ति। एतत् बङ्गळूरात् 673 दूरे अस्ति। एतत् आन्तरभ्य रेल स्थानकं होस्पेट च विमानपत्तनं जिंडल नगर विजयनगरं स्तः। गोवा बंगलूराभ्यां रात्रौ लोकयानानि अपि लभ्यन्ते। प्लेस
हिस्ट्री स्थानवृत्तान्तम् ऐतिहासिकं यथा काकित्यदेशस्य राजा श्री प्रतापरुद्रः 12 शताब्दपूर्वे एतस्थाने अरक्षत्। हरिहर एकं च बुक्का एकं द्वौ भ्रातरौ श्री प्रतापरुद्रस्य राज्ये कोशककर्म सचिवौ अभवताम्। 12 शताब्दे मोहम्मद बिन तुगलक प्रतापरुद्रं जयतवान् आसीत्। काकित्यदेशं पूर्णतः नाशम् अभवत्। प्राचीन अस्माकरान् अपि नाशम् अभवन्। तत्समये द्वौ भ्रातरौ लघुसैनिकैः श्री शृङ्गेरी शारदापीठस्य 12 जगद्गुरोः आश्रयं प्राप्तवन्तौ आस्ताम्। तदनन्तरं तौ विजयनगरसाम्राज्यं 14 शताब्दे हम्पी राजधानीयाः समर्थयितवन्तौ। शनैः हम्पी मन्दिरैः च वाणिज्यापणैः धनस्थं च समृद्धं देशम् अभवत्। तत्समये एतत् भारतस्य विभवतं नागरान् एकम् अपि अभवत्। अतः पसीरियाय च पोर्चुगल्लात् अनेक वाणिजाः एतत् नगरम् अलोभयन्। 16 शताब्दे उत्तरतः विजयनगरसाम्राज्यं मौसुलेन अजयत्। तत्पश्चात् हम्पी ध्वंसीनगरेण अगादत। धार्मिकवृत्तान्तम् पौराणिक हिस्ट्री हम्पी नगरं रामायणे अपि उपन्यसतः। एतत् पम्पाक्षेत्रं नाम्ना प्रसिद्धम् अभवत्। एतस्य नाम अन्यपुराणायां किष्किन्धाक्षेत्रम् अथवा भास्करक्षेत्रम् अभवत्। यथा रामायणस्य किष्किन्धाकाण्डे उक्तः रामलक्ष्मणौ हनुमान् सुग्रीवौ अत्र एव प्रथमसमये मिलितवन्तौ। पम्पाक्षेत्रं नाम पार्वतीदेव्याः नाम्नः निर्विक्तिः। पार्वतीदेव्याः पुराणे अन्य एकनाम पम्पा अपि अस्ति। हम्पी नगरम् एकं धर्मकेन्द्र अभवत्। हम्पी नगराः एकसुन्दर धार्मिककथां पश्यामः। यथा वयं जानामः पार्वतीदेवी पर्वतराजपुत्रीं जाताः। यदा सा वर्धिता भगवन् महादेवं विवाहितुम् इच्छाम् असूचयत्। यथा महादेवस्य व्यक्तित्वं भस्मनावृतम् अभवति तथा तस्याः पितरौ अनिच्छुकम् आस्ताम्। अतः तौ ताम् अलभ्यताम्। परन्तु सा दृढा आसीत्। भगवान् महादेवः तत्समये गम्भीरध्याने अभवत्। पार्वती ध्यानं प्राप्तुं तं जागृतुं प्रयत्नं कृतवती। एतस्मिन् अन्तरे इन्द्रः पार्वतीयाः सहायार्थं प्रयत्नं कृतवान्। शिवस्य तपस्यं भङ्गाय कामदेवं प्रेषितवान्। कामदेवः कामुकः प्रेमस्य च कामस्य देवं भवति। कामदेवः ध्यायमानं महादेवं समीपम् अयतत। कामदेवः महादेवं लक्ष्य कृत्वा कामबाणम् असच्चयत्। महादेवः क्रुद्धः भूत्वा ललाटे स्थितं तृतीयनेत्रम् अविदीर्यत। तेन कामदेवः भस्मीभूतस्तदत्तः। परन्तु पार्वती अद्यापि स्वनिर्णये दृढाः एव आसीत्। सः स्वलक्ष्यं प्राप्तुं ध्यानं कर्तुम् आरब्धाः। वर्षाणि व्यतीतानि। तस्याः दृढनिश्चयेन भगवान् महादेवः प्रभावितः अभवत्। परन्तु
सः तां परिरक्षितुं निश्चितवान्। सः पार्वतीं वृद्धरूपेण वेषं धृत्वा मिलितवान्। महादेवस्य व्यक्तिसमयैश्चातम् अलभ्यत। पार्वती क्रुद्धाः भूत्वा तं महादेवविषये दुष्टं वदताम् अतर्जयत्। तस्याः दृढतायाः विषये भगवान् महादेवः निश्चिन्तः अभवत्। भगवान् महादेवः स्वरूपे आगत्य उक्तवान्, भवतः मयि आदरस्य प्रेमस्य च विषये अहं प्रभावितः अस्मि। अहं त्वां विवाहयिष्यामि। पश्चात् तयोः विवाहम् अभवत्। पार्वतीयाः अनुरोधेन कामदेवः अपि पुनर्जीवनं प्राप्तवान्। स्थालपुराणानुसारेण पार्वती देवी हेमकूटपर्वते एव ध्यानं कृतवती आसीत्। हेमकूटपर्वतं हम्पीनगरस्य भागम् अस्ति। एतस्मिन् आधारे महादेवः पंपापति नाम्ना अर्थात् पंपायाः पति अपि आह्वयतः। हेमकूटपर्वतस्य समीपे स्थिता नदीं पंपानदीम् इति प्रसिद्धाः अभवत्। पश्चात् 12तः 14पर्यन्तं होय्सले-रामराज्यस्य राजानः हम्पीनगरे हम्पादेवीं च महादेवम् अनेकानि मन्दिराणि निर्मितवन्तः। अराउण्ड् हम्पी, परितः हम्पी। हम्पी क्षेत्रे बहवः लोकप्रियमन्दिराणि आसन्। तानि श्री विरूपाक्षः, श्रीकृष्णः, श्री अच्युतरायः, श्री कोदण्डरामः, श्री हाजरारामः, श्री पट्टाभिरामः, गणगीटी जैनमन्दिराणि सन्ति। यथा सर्वेषां विश्वासः विरूपाक्षमन्दिरम् आदिशङ्करस्य कालात् एव आसीत्। विश्वस्य विभिन्नभागेभ्यः बहवः जनाः एतानि मन्दिराणि आगतवन्तः। इदमपि अवगम्यते यत् यस्य मन्दिरस्य बालकृष्णस्य मूलप्रतिमा अधुना चेन्नै संग्रहालये अस्ति। हेमकूटपर्वतक्षेत्रे अर्थात् हम्पी नगरे 30 अधिकानि लघुमन्दिराणि सन्ति। हम्पी नगरस्य केषुचित् मन्दिरेषु निविशित पाकशालां च प्रायः 100 शम्भयुक्तानि भोजनशालाम् अभवन्। हम्पी नगरे समर्पिता सार्वजनिक भोजनशालायाम् अनेकानि व्यञ्जनानि शिलायाम् उत्कीर्णाः आसन्। एतेषु अधिकांशः मौसुल आक्रमणकाले नष्टम् अभवन्। करंट स्टेटस वर्तमानस्थिति। हम्पी नगरस्थलं बहुपर्यन्तं बहुधा उपेक्षितम् एव अभवत्। केवलं 19 शताब्दं मध्ये अलेक्जेंडर ग्रीन्ला इत्येन हम्पी नगरस्य विध्वस्त अस्मारकाणां छायाचित्राणां सूचीपत्रं निर्मायते। एतानि छायाचित्राणि यूनैटेड् किंगडम देशस्य एकस्मिन् निजसङ्ग्रहे स्थापितानि आसन्। अनन्तरं 20 शताब्दे एव एतानि छायापत्राणि प्रकाशितानि। तत्पश्चात् हम्पी स्थलं यूनेस्को द्वारा विश्वविरासतत्त्वरूपेण वर्ल्ड हेरिटेज साइट
घोषितं यदा समयम् अन्मन्यते चेत् भवान् स्वयमेव द्रष्टुं हम्पीनगरं गन्तुं शक्यते खलु? धन्यवादः। इदानीम् ऐक्यमन्त्रम्। यं वैदिका मन्त्रदृशः पुराणा इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन् इति बौद्धजैनाः सच्छ्री अकालेति च सिक्खसन्तः शास्तेति केचित् प्रकृतिकुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः। अद्यतनकार्यक्रमस्य समापनं भवति। श्वः मिलामः। धन्यवादः।